ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षट्षष्टितमं दशकम् गोपीजनाह्लादनवर्णनम्। उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितौ विधातुम् कृतमतिरपिता जगाथ वाममिव। गगनगतं मुनिनिवहम् श्रावयितुं जगिथ कुलवधूधर्मम्। धर्म्यं खलु ते वचनम् कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपाम् वाणीमेणीदृशः परन्दीनाः मामा करुणा सिन्धो परित्यजेत्यतिचिरौ विलेपुस्ताः। तासां रुदितैर्लपितैः करुणाकुलमानसो मुरारे त्वम् ताभिः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकरस्यन्दलसत्सुन्दर यमुना तटान्तवीथीषु गोपीजनोत्तरीयैः आपादितसंस्तरोऽन्यशीदस्त्वम्। सुमधुरनर्मालपणैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली च कृशे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतन्तासाम् तदपि विभोरसविवशः स्वान्तानां कान्त सुभ्रुवामदधाः। कन्दलितघर्मलेशम् कुन्दमृदुस्मेरवक्त्रपाथोजम् नन्दसुतत्वान्त्रिजगत् सुन्दरमुपगूह्य नन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वम् नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधर साधु परीरम्भलोलुपात्मानम् आराधये भवन्तम् पवनपुराधीश शमय सकलगदान्।
इति श्रीमन्नारायणीये गोपीजनाह्लादनवर्णनं नाम षट्षष्टितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।